தசகம் 65 கோபியரின் பகவத் சமீப பிராப்தி. கோபீஜனாய கதிதம் நியமாவசானே வாரோத்சவம் த்வமத சாதயிதும் பிரவృత్తః சாந்திரேண சந்திரமஹசா சிசிரீகிருதாசே பிராபூரயோ முரளிகாம் யமுனாவனாந்தே. சம்மூர்ச்சனாபிருதிதஸ்வரமண்டலாபிः சம்மூர்ச்சயந்தம் அகிலம் புவனாந்தராளம் त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः। तागेहकृत्यनिरतास्तनयप्रसक्ताः कान्तोपसेवन पराश्च सरोरुहाक्ष्यः सर्वं विसृज्य मुरलीरव मोहितास्ते कान्दारदेशमयि कान्दतनो समेताः। काश्चिन्निजाङ्ग परिभूषणमादधानाः वेणुप्रणादमुपकर्ण्य कृतार्धभूषाः त्वामागताननु तथैव विभूषितभ्यः तायेष संरुरुचिरे तव लोचनाय। हारं नितम्बभुवि काचन धारयन्ति काञ्चीं च कण्डभुवि देवसमागतां त्वां हारित्वमात्मजघनस्य मुकुन्द तुभ्यं व्यक्तं बभाष इव मुग्धमुखी विशेषात्। काचित्कुजे पुनरसज्जित कञ्जुलीका व्यामोहत परवधूभिरलक्ष्यमाणा त्वामाययौ निरुपम प्रणयादिभार राज्याभिषेकविधये कलशीधरेव। काश्चिद्गृहात् किल निरेतुमपारयन्त्यः त्वामेव देव हृदये सुदृढं विभाव्य देहं विधूय परचित्सुख रूपमेकं त्वामाविशन् परमिमा ननु धन्यधन्याः। जारात्मना न परमात्मतया स्मरन्त्यो नार्यो गता परमहंसगतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन् अमृतमश्रममश्नुवीय। अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मितार्द्र वदनः करुणावलोकी निस्सीमकान्तिजलधि त्वमवेक्ष्यमाणो विश्वैकहृद्य हर मे पवनेश रोगान्।